देवता अमृतां शुद्धवो भानुरुति बीजं देवकी नन्दन षष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दके चक्रेति कीलकं शाङ्गदन्वागधाधरैत्यस्त्रं तथाङ्गपाणिरक्षोपीति नेत्रं त्रिसामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् महाविष्णु कैंकर्य रूपे श्री सहस्रनाम नियोगः ध्यानम् అక్కడ శ్రీ నల్లపోచమ్మ తల్లి కార్తీక మాసంలో ఎలా కొలువై ఉన్నారో చూడండి. అలాగే మద్ది మైసమ్మ, ఇక్కడ పోచమ్మ, ఇక్కడ మద్ది మైసమ్మ.